आदौ कर्मप्रसङ्गात् कलयति कलुषं मातृकुक्षौ स्थितं माम्। विण्मूत्रामेध्यमध्ये क्वथयति नितरां जाठरो जातवेदाः। यद्यद् वै तत्र दुःखं व्यथयति नितरां शक्यते केन वक्तुम्। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। बाल्ये दुःखातिरेकान्मललुलितवपुस्तन्यपाने पिपासा नो शक्तश्चेन्द्रियेभ्यो भवगुणजनिता जन्तवो मां तुदन्ति। नानारोगादिदुःखाद्रुदनपरवशः शङ्करन्न स्मरामि। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। प्रौढोऽहं यौवनस्थो विषयविषधरैः पञ्चभिरमरमसन्धौ दष्टो नष्टो विवेकस्तुतधनयुवतिः स्वादसौख्ये निषण्णः। शैवी चिन्ताविहीनं मम हृदयमहो मानगर्वाधिरूढम्। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। वार्धक्ये चेन्द्रियाणां विगतगतिमतिश्चाधिदैवादितापैः पापैरोगैर्वियोगैस्त्वनवसितवपुः प्रौढिहीनं च दीनम्। मिथ्यामोहाभिलाषैर्भ्रमति मम मनो धुर्जटेर्ध्यानशून्यम्। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। नो शक्यं स्मार्तकर्म प्रतिपदगहन प्रत्यवायाकुलाख्यम्। श्रौते वार्ता कथं मे द्विजकुलविहिते ब्रह्ममार्गे सुरारे। ज्ञातो धर्मो विचारैः श्रवणमननयोः किं निदिध्यासितव्यम्। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। स्नात्वा प्रत्यूषकाले स्नपनविधिविधौ नाहृतं गाङ्गतोऽयम्। पूजार्थं वा कदाचित् बहुतरगहनात् खण्डबिल्वीदलानि। नानीता पद्ममाला सरसि विकसिता गन्धपुष्पैस्त्वदर्थम्। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। दुग्धैर्मध्वाज्ययुक्तैर्दधिसितसहितैः स्नापितं नैव लिङ्गम्। नो लिप्तं चन्दनाद्यैः कनकविरचितं पूजितं न प्रसूनैः। धूपैः कर्पूरदीपैर्विविधरसयुतैर्नैव भक्षोपहारैः। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। ध्यात्वा चित्ते शिवाख्यं प्रचुरतरधनन्नैव दत्तं द्विजेभ्यो। अव्यन्ते लक्षसङ्ख्यैर्हुतवहनवदने नार्पितं बीजमन्त्रैः। नो तप्तं गाङ्गतीरे व्रतजपनियमैरुद्रजाप्यैर्न वेदैः। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। स्थित्वा स्थाने सरोजे प्रणवमयमरुत्कुण्डले सूक्ष्ममार्गे शान्ते स्वान्ते प्रलीने प्रकटितविभवे ज्योतिरूपे पराख्ये। लिङ्गज्ञे ब्रह्मवाक्ये सकलतनुगतं शङ्करन्न स्मरामि। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। नग्नो निस्सङ्गशुद्धस्त्रिगुणविरहितो ध्वस्तमोहान्धकारो नासाग्रेऽन्यस्तदृष्टिर्विदितभवगुणो नैव दृष्टः कदाचित्। उन्मन्यावस्थया त्वां विगतकलिमलं शङ्करन्न स्मरामि। क्षन्तव्यो मे पराधः शिव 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 भो श्रीमहादेव शम्भो। चन्द्रोद्भासितशेखरे स्मरहरे गङ्गाधरे शङ्करे सर्पैर्भूषितकण्ठकर्णविवरे नेत्रोत्थवैश्वानरे दन्तित्वक्रुतसुन्दराम्बरधरे त्रैलोक्यसारे हरे। मोक्षार्थं कुरु चित्तवृत्तिमखिला मन्यैस्तु किं कर्मभिः। किं वानेन धनेन वाजिकरिभिः प्राप्तेन राज्येन किम्। किं वा पुत्रकलत्रमित्रपशुभिर्देहेन गेहेन किम्। ज्ञात्वैतत्क्षणभङ्गुरं सपतिरे त्याज्यं मनो दूरतः। स्वात्मार्थं गुरुवाक्यतो भज भज श्रीपार्वतीवल्लभम्। आयुर्नश्यति पश्यतां प्रतिदिनं याति क्षयं यौवनम्। प्रत्यायान्ति गताः पुनर्न दिवसा कालो जगद्भक्षकः। लक्ष्मीस्तोयतरङ्गभङ्गचपला विद्युज्जलं जीवितम्। तस्मान्मां शरणागतं शरणदत्वं रक्ष रक्षाधुना। करचरणकृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधं विहितमविहितं वा सर्वमेतत्क्षमस्व। जय जय करुणाब्धे श्री महादेव शंभो। श्रीमच्छङ्कराचार्य विरचितं शिवापराध क्षमापन स्तोत्रम्। श्री साम्ब सदाशिव चरणार्पणमस्तु।